विराडापच्छन्दागं तेजोगं चाप सत्यमाप सर्वा देवता भूर्भुवस्स वरापवम् अग्निं प्रोक्ष्य पूजा द्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य संकल्पं प्रणव सर्वदेव प्राणायामयोगः प्राणायाम ओम भो ओम भो ओम स्वाहा महां जनतव ओम सत्यं तत्सतुरेण्यं भर्गो देवसिन्धियो जन प्रचोमा भज्योद्र सोमृतं ब्रह्मा भोर्भोत्र చేతిలో తీసుకున్నాడు అమ్మగారికి అద్య పూర్వోక్త ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శోభితౌ అస్య దేవదేవస్య గంగా పార్వతి पर्वत गंगा पर्वतवर्धिनी समेत रामलिंगेश्वर स्वामी देवता प्रीत्यर्थम मम गोत्र उद्भवस्य हरित सुगोत्रोद्भवस्य उमा महेश्वर नामधेयस्य धर्मपत्न्याः सुमित्रा नाम्न्याः वेंकटराजेश पुत्रकस्य वेंकटराजेश नामधेयस्य पुत्रिकस्य राधिका कोडल वेंकटराजेश धर्मपत्न्याः राधिका नाम्न्याः कार्तिकेय पुत्रकस्य कार्तिकेय नामधेयस्य भारद्वाज गोत्रोद्भवस्य राजेश कुमार नामधेयस्य पवनहारिका नामधेयस्य रितेश नामधेयस्य सह मम सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं मम गृहे धनकनक वस्तुवाहन आयुरारोग्य भोगभाग्य विद्या उद्योग व्यापार अभिवृद्ध्यर्थं सकल कार्य दिग्विजयार्थं सकल गंडदोष दुर्दोष परिहारार्थं महामृत्युंजय दोष अपमृत्यु दोष परिहारार्थं महामृत्युंजय मंत्र सहित रुद्रहोमं अहं आचार्य केन कारयिष्ये తీసుకోండి స్వాహ అన్నప్పుడు వేయండి దాంట్లో హవిస్ ఉంది కదా దాంట్లో నెయ్యి దాంట్లో కాలుతుంది కదా ఈ 3 వేళతో వేసుకున్నాను ఈ 3 వేళతో స్వాహ अस्य श्री रुद्राद्यामगोरुषयनुष्टप्यतः संकर्षमूर्ति स्वरूपो सावच्च परमपुरुष सहेश रुद्रो देव नमः शिवाय शिवतराशिके महादेवाय केलकं सांब सदाशिव प्रसादित्यते रुद्र शतरुद्रीये रुद्रहोमं होष्ये चंद्राके ओम नमस्ते रुद्रमन्यवतो दैशवे नमः नमस्ते स्तुतन्मने बाहुभ्यावतो ते नमः स्वाहा यात ईश्वस्यवतमा शिवं भवो तेदनुः शिवाचरव्यायातवतया नो रुद्रपदय स्वाहा याते रुद्र शिवा तनोर घोरा पापकाशिनी तया नस्तनुवासन्तवया गिरिसन्ताभ्यचाकसी स्वाहा यामिषुं गिरिसन्तास्ते विवर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमाहेगुं शिवपुरुषं जगतः स्वाहा शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदक्ष्मकं सुमनासद स्वाहा अद्य वचतदिभक्ता प्रथमो दैव्यो विशक अहेङ्गुच्च सर्वाण्यं भयः सर्वाश्चातु धान्यः स्वाहा असौ यस्थाब्रो अरुणतो वृष्यमङ्गलः ये चेमागुं रुद्राभितो दिक्षुसदासुसो ईशागुं हेडयीमहे स्वाहा असव्यवसर्पति नीलग्रीवो विलोहितः उतैनं गोपा दृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टोमयाति नः स्वाहा ओम नमः शिवाय नमोस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानो हन्त्येभ्यो कर्णमः स्वाहा प्रमुच्य धन्वनस्तमभयोरात्मयोज्यान् याच्यते हस्तयशवपराता भगवोपः स्वाहा अवतत्य धनुस्त्वगं सहस्राक्षशतेषु ते निशीर्य जल्यानामुखा शिवो न सुमना भव स्वाहा विच्युन्दनकभद्युना विशल्यो बाणवागमुता अनेशन्नशेषवापुरुष्य निषङ्गति स्वाहा याते हेतिर्वीडुष्टमस्ते बभूव ते धनुः तयास्मान् विश्वदस्त्वमक्ष्मया परिभुज स्वाहा
नमस्ते अश्वायुधाय अनातताय धृष्णवे उभाभ्यामुदे नमो बाहुभ्यां तव धन्वने स्वाहा परिचेदन्मनो ये तीरस्मानुरक्त विश्वदः अधो विशदस्तवारे अस्मन्निदहितग् स्वाहा नमो हिरण्यवाहिवे सेनान्यदिशाञ्चपतये नमः स्वाहा नमो वृक्षेभ्यो ऋकेशेभ्यः पशूनां पतये नमः स्वाहा नमः सस्पिञ्जराय त्विषेमते पत्येनां पतये नमो नमः स्वाहा नमो बब्लुषाविव्याधिने अन्नानां पतये नमो नमः स्वाहा नमो हरिकेशोपवीतिने पुष्टानां पतये नमः स्वाहा नमो भवस्येत्ये जगतां पतये नमो स्वाहा नमो रुद्राय तथाविने क्षेत्राणां पतये नमः स्वाहा नमः श्रोताय हन्त्याय वनानां पतये नमः स्वाहा नमो रोहिताय स्तपतये वृक्षाणां पतये नमः स्वाहा नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमः स्वाहा नमो भुवन्तये वारिवस्कृत औषधीनां पतये नमः स्वाहा नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमः स्वाहा नमः कृष्णवीताय धावते सत्त्वनां पतये नमः स्वाहा नमः सहमानाय निव्येदन आव्यादिनीनां पतये नमः स्वाहा नमः ककुबाय निषङ्गिणे स्तेनानां पतये नमः स्वाहा नमो निषङ्गिणे शुतपते तस्कराणां पतये नमः स्वाहा नमो वञ्चते परवञ्चते स्थायूनां पतये नमः स्वाहा नमो निचेरवे परिचरारण्यानां पतये नमो नमः स्वाहा नमः श्रकादिभ्यो जगागं संज्ञामष्टदां पतये नमः स्वाहा नमाजिमद्यो नक्तञ्चरद्य प्रकृन्तानां पतये नमः स्वाहा नमः उष्णेषणे गिरिचराय कुलुञ्चानां पतये नमः स्वाहा नमः युषमद्यो धन्वभिभ्यश्च वो नमः स्वाहा नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः स्वाहा नमः आयच्छद्भ्यो विशुदद्भ्यश्च वो नमः स्वाहा नमो अस्यद्भ्यो विद्यद्भ्यश्च वो नमः स्वाहा नमः आसीनेभ्यस्यानेभ्यश्च वो नमः स्वाहा नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमः स्वाहा नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमः स्वाहा नमः सवाभ्यः सभावृभ्यश्च वो स्वाहा नमो अश्वेभ्यो सुवृभ्यश्च वो नमः स्वाहा नमः आव्यादिनेभ्यो विविद्यन्तेभ्यश्च वो नमः स्वाहा नमः उगणाभ्यः सृगंहति अतिभ्यश्च वो नमः स्वाहा नमः कृष्येभ्यो कृत्सपतिभ्यश्च वो नमः स्वाहा नमः व्रातेभ्यो रातपतिभ्यश्च वो नमः स्वाहा नमः गणेभ्यो गणपतिभ्यश्च वो नमः स्वाहा नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः स्वाहा नमो महद्भ्यक्षुल्लकेभ्यश्च वो नमः स्वाहा नमो रतिभ्यो रतिभ्यश्च वो नमः स्वाहा नमो रतेभ्यो रतपतिभ्यश्च वो नमः स्वाहा नमः सेनाभ्यः सेनानिभ्यश्च वो नमः स्वाहा नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमः स्वाहा नमः तक्षभ्यो रथगारेभ्यश्च वो नमः स्वाहा नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः स्वाहा नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः स्वाहा नमः युषकृभ्यो धर्मकृभ्यश्च वो नमः स्वाहा नमः मृगेभ्यः स्वनेभ्यश्च वो नमः स्वाहा नमः स्वेभ्यः स्वपतिभ्यश्च वो नमः स्वाहा नमो भवाच रुद्राच स्वाहा नमः सर्वाच पशुपतये च स्वाहा नमो नीलग्रीवाच शीतकण्ठाय स्वाहा नमः कपर्दिने जीवप्तकेशाय स्वाहा नमः सहस्राक्षाय च शतधन्वने च स्वाहा नमो गिरिशाय च विविष्टाय च स्वाहा नमो मेढुष्टमाय च शुभते च स्वाहा नमः ह्रस्वाय च वामनाय च स्वाहा नमः बृहदे च वर्षयसे च स्वाहा नमः रुद्राय च समवर्धने च स्वाहा नमो अग्रयाय च प्रथमाय च स्वाहा नमः आसवे च अग्राय च स्वाहा नमः शीघ्राय च शीघ्राय च स्वाहा नमः उर्ण्याय च वस्वन्याय च स्वाहा नमः स्रोतस्याय च दिव्याय च स्वाहा ఒకే చోట లేకుండా కొంచెం జాల మీద కాకుండా కొంచెం नमः शीघ्राय च शीघ्राय च स्वाहा नमः उर्ण्याय च वस्वन्याय च स्वाहा नमः स्रोतस्याय च दीप्याय च स्वाहा नमः ज्येष्ठाय च कनिष्ठाय च स्वाहा नमः पूर्वजाय च परजाय च स्वाहा नमः मध्यमाय च पगल्वाय च स्वाहा नमः जगन्याय च बुद्ध्याय च स्वाहा नमः सोभ्याय च प्रतिसर्याय च स्वाहा नमो याम्याय च क्षेम्याय च स्वाहा नमः उर्वर्याय च खल्याय च स्वाहा नमः श्लोक्याय च अवसान्याय च स्वाहा नमः वन्याय च कक्षाय च स्वाहा
नमः श्रवाय च प्रतिश्रवाय च स्वाहा नमः आशुषेनाय च सुरदाय च स्वाहा नमः सोराय च वभिर्दते च स्वाहा नमः वर्मिणे च वरुधिने च स्वाहा नमः बिल्मिने च कवचने च स्वाहा नमः श्रुताय च श्रुतसेनाय च स्वाहा नमो दुन्दुभ्याय च हरण्याय च स्वाहा नमो धृष्णवे च प्रमुसाय च स्वाहा नमो दूताय च प्रहिताय च स्वाहा नमो निषङ्गिने च शतपते च स्वाहा नमस्तेष्णे शवे च आयुधिने च स्वाहा नमः स्वायुधाय च सुतन्वने च स्वाहा नमः श्रुत्याय च मध्याय च स्वाहा नमः काट्याय च नित्याय च स्वाहा नमः सोद्याय च सरस्याय च स्वाहा नमो नाद्याय च वर्षन्त्याय च स्वाहा नमः कोप्याय च वट्याय च स्वाहा नमो वर्ष्याय च वर्ष्याय च स्वाहा नमो मेघ्याय च विद्युत्याय च स्वाहा नमः ईद्र्याय च तप्याय च स्वाहा नमः वाक्याय च रेश्म्याय च स्वाहा नमो वास्तव्याय च वास्तुवाय च स्वाहा नमः सोमाय च रुद्राय च स्वाहा नमः ताम्राय च रुणाय च स्वाहा नमः शङ्गाय च पशुपतये च स्वाहा नमः उग्राय च भीमाय च स्वाहा नमो अग्रे वधाय च दूरे वधाय च स्वाहा नमो हन्त्रे च नियसे च स्वाहा नमो ऋक्षेभ्यो हरिकेशेभ्यः स्वाहा नमस्ताराय स्वाहा नमः शम्भवे च मयोभवाय च स्वाहा नमः शङ्कराय च मस्कराय च स्वाहा नमः शिवाय च शिवतराय च स्वाहा नमस्तेभ्याय च गोल्याय च स्वाहा नमः पार्याय च वार्याय च स्वाहा नमः प्रतरणाय चोत्तरणाय च स्वाहा नमः आतार्याय च लाद्याय च स्वाहा नमः शिष्याय च पेन्याय च स्वाहा नमः शिखत्याय च प्रवाक्याय च स्वाहा नमः ईण्याय च प्रपद्याय च स्वाहा नमः केकुंसराय च क्षणाय च स्वाहा नमः कभद्दिने च पुलस्तये च स्वाहा नमः गोष्ठ्याय च कृत्याय च स्वाहा नमः तल्प्याय च गेक्याय च स्वाहा नमः काक्याय च कक्वरेष्ठाय च स्वाहा नमः हृदयाय च मेष्पाय च स्वाहा नमः पागुंसव्याय च रस्याय च स्वाहा नमः शुष्क्याय च ऋत्याय च स्वाहा नमो लोप्याय च लोप्याय च स्वाहा नमः उर्म्याय च सुम्याय च स्वाहा नमः पन्याय च पन्नसिद्ध्याय च स्वाहा नमः अपकरमाणाय च विघ्नते च स्वाहा नमः क्षतते च प्रक्षतते च स्वाहा नमः वक्रिकेभ्यो देवानागं हृदयेभ्यः स्वाहा नमः विक्षीणकेभ्यो देवानागं हृदयेभ्यः स्वाहा नमः विचिन्वत्केभ्यो देवानागं हृदयेभ्यः स्वाहा नमः अनिरतेभ्यो देवानागं हृदयेभ्यः स्वाहा नमः आमीवत्केभ्यो देवानागं हृदयेभ्यः स्वाहा नमः आमीवत्केभ्यो देवानागं हृदयेभ्यः स्वाहा द्रापे अन्धसस्पते दरिद्रन्नीललोहित येषां पुरुषाणामेषां पशो नामाभिर्मा रोमो येषां किञ्चनामम स्वाहा या ते रुद्रशिवा तनु शिवा विश्वाह वेषजी शिवा रुद्रस्य वेषजी तया नो मृडजीवसे स्वाहा इमागुं रुद्राय तवसेकवर्तिने क्षेद्वीराय प्रपरामहे मतिं यथा नस्यम सद्वपदे चतुष्पदे विश्वं पुष्टिं ग्रामे अस्मिन्ननातरग् स्वाहा मृडानो रुद्रातनो मयस्कृतिक्षेद्वीराय नमसा विदेमते यच्छञ्चोच्चमनलाय जापिता तदस्यामृतवरुद्रप्रणीतौ स्वाहा मानो महान्तमतमानो अर्भकं मानो उच्छन्तमतमानो उच्छतं मानो वदेत्पतनं मोदमातरं च प्रियामानस्तनुगो रुद्ररीदिश स्वाहा मानस्तोकेतनयो मानो आयुष्यमानो घोषमानो अश्वेषु रीरिष वीरान्मानो रुद्रवामितो विधिरविष्मन्तो नमसा विधेमते स्वाहा आरात्ते गोग्रवृतपौरुषग्ने क्षेद्वीराय सुम्रमस्मेते अस्तु रक्षाचरोदिच प्रोक्यदाचनस्यर्मयच्चद्विवरः स्वाहा स्तोये श्रुतं गत्तदुलं युवानं मृगन्न भीममपहत्नमग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्युपन्तु सेना स्वाहा परिणो रुद्रसेते रुणक्तपरिदेष्वस्य दुर्मतिलघायो कवस्तिरा भगवद्यस्वरश्वमेज्वस्तोकातनाय मृडय स्वाहा मेडुष्टमशिवतमशिवो न सुमना भव परमेरुक्षाय धनिदाय कृत्यं वसान आचर पिनाकं विप्रदागहि स्वाहा विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं येतो योन्यमन्यमस्मन्युपन्तु ता स्वाहा सहस्राणि सहस्रदा बाहो तव हेतयः ताशामीशानो भगवः पराचीना मुखाकृते स्वाहा सहस्राणि सहस्रतो ये रुद्राधिभूम्याः येषाकं सहस्रयोजने वधन्वानि तन्मसे स्वाहा अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि शेषाकं सहस्रयोजने वधन्वानि तन्मसे स्वाहा नीलग्रीवासि दिगन्ताः सर्वादक्षमाचराः
येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा नीलग्रीवाशिनिघण्टा दिवगं रुद्रा उपसृताः येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा ये वृक्षे सुत्पिञ्जरा नीलग्रीवा विलोहिताः येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा ये भूतानामधिपतयो विशकासक्कपद्दिनः येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा ये अन्येषु विद्यन्ते पात्रेषु गुप्तो जनानो येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा ये पदाम्बतिरक्षैलभृदायव्युदः येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा ये तीर्थानि प्रचलन्ति शुकावन्तोऽनुषङ्गिणः येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा ये एतावन्तस्य भूयागं सच्चदिशो रुद्रावितस्थिरे येषागं सहस्रयोजने वदन्वानि धर्मसि स्वाहा नमो रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दश उदीची दश ऊर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते यद्विष्णो यच्छनो द्विच्युतं भोजम्भे ददामि स्वाहा नमो रुद्रेभ्यो ये अन्तरिक्षे येषां वातैषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दश उदीची दश ऊर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते यद्विष्णो यच्छनो द्विच्युतं भोजम्भे ददामि स्वाहा नमो रुद्रेभ्यो ये दिवि येषां वर्षमिश्वस्तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दश उदीची दश ऊर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यद्विष्णो यच्छनो द्विच्युतं भोजम्भे ददामि स्वाहा रुद्राय इदं नमः చెప్పండి रुद्राय इदं नमः अथ रुद्रजमकस्वाहाकाराः हरिः ओम् अग्ना विष्णो सजोषसे मा वर्धन्तु भाङ्गिरः यम्नैर्वाजे विरातग् स्वाहा अग्रा विष्णुमिभ्याम् इदं नमः ओम् रुद्राय इदं नमः అనుకుంటే रुद्राय इदं नमः అంటూ అంటే ఇదంతా వేసినంతా ఆయనకి ఇస్తున్నట్టు वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे बालश्च मे ज्ञानश्च मे सुच्च मे चित्तञ्च माधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मवोजश्च मे सहश्च वायुश्च मे जरा च महात्मा च मे तनोश्च मे शर्म च मे वर्म च मे अंगानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे स्वाहा वाजादिभ्यो देवताभ्यो नमः ज्येष्ठं च महाधिपत्यं च मे मन्युश्च मे भावश्च मे अमश्च मे अम्भश्च मे जयमा च मे महिमा च मे भरिमा च मे प्रतिमा च मे भस्मा च मे द्रागुया च मे रुद्धं च मे रुद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनञ्च मे वृषश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे शोक्तञ्च मे सुखदञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुपदञ्च मे रुद्धञ्च मरुद्धश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे स्वाहा ज्येष्ठादिभ्यो देवताभ्यो नमः संच मे मयश्च मे प्रियञ्च मे अनुगामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगच्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविश्च मे अज्ञात्रञ्च मे सूच्च मे प्रसूच्च मे शीरञ्च वलयञ्च मे ऋतञ्च अमृतञ्च मे क्ष्मञ्च मे अनामयुश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे मेन मित्रञ्च मे भयञ्च मे सुगञ्च मे शैरञ्च मे शोषा च मे सुदिनञ्च मे स्वाहा समादिभ्यो देवताभ्यो नमः ऊर्क्ष मे सोमृताच्च मे भयश्च मे रसश्च मे घृतञ्च मे मधुच मे सग्धिश्च मे सवीतिश्च मे कृषिश्च मे रुष्टिश्च मे जैत्रञ्च मौद्विज्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे अक्षितिश्च मे क्रोयवाच्च मे अन्नञ्च मे अक्षुश्च मे स्पीढयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसूराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवालाश्च मे स्वाहा ऊर्ध्वादिभ्यः देवताभ्यो नमः
अश्म्याच मे मृत्तिकाच मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे अयश्च मे शीसञ्च मे त्रवश्च मे श्यामञ्च मे लोहञ्च मे अग्रश्च मे आपश्च मे वीरुतश्च मे ओषधयश्च मे कृष्णभच्चञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे हेमश्च मे इतिश्च मे गतिश्च मे स्वाहा अस्मादिभ्यो देवताभ्यो नमः अग्रेश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे पूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे त्वष्टा च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे अश्वनौ च महेन्द्रश्च मे मरुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्षं च महेन्द्रश्च मे द्यौश्च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे मोद्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे स्वाहा अग्नि इंद्राभ्ये देवताभ्यो इदं न मम अगुंसुश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च म उपागुंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च म ग्रणयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राह्याश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पोष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे स्वाहा अगुंस्वादिभ्यो देवताभ्यो नमः यद्वश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृशश्च मे समसाश्च मे ग्रावाणाश्च मे स्वरवश्च मे उपरवाश्च मे दिशवणेश्च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृश्च मे आधमनीयश्च मे अग्नेयद्रञ्च मे हविर्धानञ्च मे गृहश्च मे सदश्च मे पुरोडाशाश्च मे पशताश्च मे अवभृतश्च मे स्वगाकारश्च मे स्वाहा इद्मादिभ्यो देवताभ्यो नमः अग्रश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे अदितिश्च मे दीतिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे दुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्या बृहदृतन्तरे च मे यज्ञेन कल्पतः स्वाहा अग्नादिभ्यो देवताभ्यो नमः गर्भाश्च मे वत्साश्च मे त्रयवीश्च मे त्रिवी च मे द्वितीयवाच्च मे द्वितीयो ईच मे पञ्चाभिश्च मे पञ्चावी च मे द्रवश्चिच्च मे द्रवश्च मे तुर्यवाच्च मे तुर्यौ हि च मे षष्ठवाच्च मे षष्ठौ हि च मे वृक्षा च मे पशवशा च मे ऋषभयश्च मे वेहाश्च मे अन्वडाश्च मे धेनुश्च मे आयुर्यज्ञेन कल्पन्तां प्राणो यज्ञेन कल्पन्तां मनो यज्ञेन कल्पन्तां व्यानो यज्ञेन कल्पन्तां चक्षुर्यज्ञेन कल्पतागुं श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतागु स्वाहा गर्भादिभ्यो देवताभ्य इदं नमः एका च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयाविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशतिश्च मे त्रयस्त्रिंशतिश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशतिश्च मे षट्त्रिंशतिश्च मे चत्वारिंशतिश्च मे चतुश्चत्वारिंशतिश्च मे अष्टाचत्वारिंशतिश्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च शुभश्च मूर्धा च व्यश्नयाश्चन्त चर्यायाश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा एकादिभ्यो स्वाहा
ఏకాదిభ్యో దేవతాభ్యో నమః పురుషోత్తమ तच्चम्या रारुणीमहे गातुं यज्ञाय गातुं यज्ञपदये देवी स्वस्तिरस्वस्तिर्मानुषेभ्योऽर्धं जगादुर्यशन्नोऽस्तुभ्यपदये स्वाहा ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सभूमिं विश्वतो हृत्वा अत्यधिष्ठदशाङ्गलग्ः स्वाहा पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्य शानः यदन्येनातिरोहति स्वाहा एतावानस्य महाम्ना अतो जायागोश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादश्चामृतन्ति विश्वाः त्रिपादोद्वौदयत्पुरुषः पादोऽस्यः भवात् पुनः ततो विश्वन्यक्रामतो शासनानशिनेऽभिस्वाः तस्मात् विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यता पश्चाद्विमतो पुरस्वाः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मस्य रद्दविश्वाः सप्तास्यासन् परिदयः त्रिसप्तसमितकृताः देवा यज्ञं तन्वानाः अबद्धन् पुरुषं वसग्स्वाः तं यज्ञं वरेषि प्रोक्षन्न पुरुषं जातमग्रतः तेन देवायजन्ता साध्यार्षश्च स्वाहा तस्मात् यज्ञाः स बहुतः संवृतं वृषदाज्यं वसो गुस्तागच्छक्रे वायव्यान् आरण्यान् ग्राम्याश्च तस्मात् यज्ञाः स्वाहा तस्मात् यज्ञाः सर्वहुतः यचः सामानि यज्ञिरे छन्दागुंस यज्ञिरे तस्मात् युस्तस्मात् जायत स्वाहा तस्मादस्वा अजायन्ता एके चोपयाततः गावो हयज्ञिरे तस्मात् जाता जावय स्वाहा यत्पुरुषं यददुः कथिताव्यकल्पयन् मुखङ्क्यमस्य गौ बाहु काभूरूपादावुच्यते स्वाहा ब्राह्मणस्य मुखमासेत् बाहुराजन्यकृतः ऊरू ततस्य यद्वैश्यः पद्यागं शूद्रजायत चन्द्रमा मनसो जातः स्वाहा चन्द्रमा मनसो जातः चक्षो सूर्यो रजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत स्वाहा नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्या भूमिर्दिशस्तोत्रात् तथा लोकागम् अकल्पयन् स्वाहा वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसस्तवारे सर्वाणि रूपाणि विचित्य धीरो नामानि कृत्वा अभिवदन् यदास्ते स्वाहा ध्याता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् विदिशच्चतस्रः तमेवं विद्वान् अमृतयः भवति नान्यः पन्थाय नायुज्यते स्वाहा यज्ञेन यज्ञमयजन्त देवाः तानि सर्वाणि प्रथमान्यासन् देहनागं महिमानस्य यन्ते यत्र पूर्वे साध्या सन्ति देवाः स्वाहा अद्य सम्भूत पृथिवी रसाश्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टाग्नितद्रूपमेति स्वाहा तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्ता तमेवं विद्वान् अमृतयः भवति नान्यः पन्था विद्यते यराय स्वाहा प्रजापतिच्छरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसा यो देवेभ्यो आतपतिः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तः देवाग्रे तदब्रवन् यस्वैवं ब्राह्मणो विद्या तस्य देवासन्वसे इच्छते रश्मि च पत्नो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण स्वाहा ओम भू स्वाहा अनुसार ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भो स्वाहा अजय नमः गुस्ताः अजय नमः गुस्ताः अर्मते नमः गुस्ताः सरस्वते नमः गुस्ताः देवसवितप्रासावीः दुर्गासुतो नवग्रह श्री सूक्तम अదే శ్రీసూక్తం దుర్గాసూక్తం నవగ్రహాలు మృత్యుంజయ త్రయంబకం మళ్ళీ ఐదేనమన్యస్వ నుదేనమన్యస్వ సరస్వతేనమన్యస్వ దేవ సవిత ప్రసువా
ओम हिरण्यवर्णामरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्द्रजङ्गामस्वं पुरुषाणं स्वाहा अश्वपूर्वां रथवज्रामस्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये शेर्मा देवी जुषतां स्वाहा कांसोऽस्मितामिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं स्वाहा पद्मे स्थितां पद्मवर्णान्तां विहोपक्वये श्रियं स्वाहा चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मेर्मेनस्य तां त्वां ऋणमि स्वाहा आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तवृक्षोऽधिबिल्वः तस्य फलानि तपसानुदन्तुमायान्तरायाश्च वाक्या लक्ष्मी स्वाहा उपैतु मां देवसः कीर्तिश्च मणिना सह प्रादुर्भूतस्मिराष्टेऽस्मिन् कीर्तिमुद्दिं ददातु मे स्वाहा क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वारिण्णुत मे गृहा स्वाहा गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गैष्णीं ईश्वरीं सर्वभूतानां तां विहोपक्वे श्रियं स्वाहा सेर्मे भजतु अलक्ष्मेर्मे नश्यतु स्वाहा मनसः काममाकोतिं वाचः सत्यमसीमहि वसूनां रूपमन्नस्य मय श्रीशतां यश स्वाहा कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं स्वाहा आपसृजन्त स्निग्धानि चक्लीतवसमे गृहे इच देवीं मातरं श्रियं वासय मे कुले स्वाहा आर्द्रां पुष्करणीं पुष्टिं मिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा आर्द्रां जक्करणीं ज्येष्ठीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्वस्वान् विन्द्यजं पुरुषानः स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा अथ दुर्गा सूक्तम् ओम श्री महालक्ष्मी नमः ओम श्री महालक्ष्मी स्वाहा ओम श्री ह्रीं क्लीं कमले कमलाय प्रसीद प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा ओम श्री ह्रीं क्लीं ऐं कमले कमलाय प्रसीद प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा ओम श्री ह्रीं क्लीं ऐं कमले कमलाय प्रसीद प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा ओम श्री ह्रीं क्लीं ऐं कमले कमलाय प्रसीद प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा ओम श्री ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा ओम श्री ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा ओम श्री ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा ओम श्री ह्रीं क्लीं ऐं कमले कमलालये प्रसीद सकल सौभाग्यदे श्री ह्रीं क्लीं ऐं जगत् प्रसूचे स्वाहा श्री जपति महालक्ष्मी इदं नमः ओम दुर्गायै नमः ओम जातवेदसे सुनवाम सोममराते यतो निदः निवेदः सनपश्यति दुर्गाणि विश्वानावेव सिन्धुन्दुरतात्यग्नि स्वाहा तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितसे नमः स्वाहा सुतरसितसे नमः स्वाहा कांसो अग्ने त्वं पारायणं यस्मान् स्वस्ति विरति दुर्गाणि स्वाहा उच्च पृथ्वी बहुलान भुर्वी भवातो कायतनयाय शिव्यो स्वाहा विश्वानिनो दुर्गा जात वेदस्सिन्धुन्न नावा दुरुता दिवर्षि अग्ने त्रिवर्णरसा गृणानो अस्माकं भूत्वविता स्वाहा कृतनाजितगुं सामानमग्निमग्रगमुवेम परमासस्तात् सरपर्षत दुर्गाणि स्वनावेव सिन्धुन्दुरुतात्यग्नि स्वाहा तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः स्वाहा अग्ने त्वं पारयानं यस्मान् स्वस्ति व्रति दुर्गाणि स्वाहा उच्च पृथ्वी बहुलान भुर्वी भवातो कायतनयाय शियो स्वाहा विश्वानिनो दुर्गा जात वेदस्सिन्धुन्न नावा दुरिता दिवर्षे अग्ने त्रिवर्णरसा गृणानो अस्माकं भूत्वविता तरुणाग स्वाहा कांसो तनुनाग स्वाहा
क्षाम देवदुर्दाते ग्रेस्वाहा प्रतोषिक विजंतरे सना सोतानं जस्य स्वाहा स्वांचा अग्ने तनुमं प्रप्रिय स्वास्वाद्य सो भगमाय स्वाहा गो विचुष्टमे जोनिषिक्तंतवे इंद्र विष्णुरुसजनागस्य पृष्ठमं संवसानो वैश्वेने वैरोचनिं कपलेषुष्टाग स्वाहा गो विचुष्टमे जोनिषिक्तंतवे इंद्र विष्णुरुसजनागस्य पृष्ठमं संवसानो वैष्णवेन लोकैहमादयन्ताग स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम सो स्वाहा ओम भूर्भुवः स्वाहा ओम दुम दुर्गाये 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 स्वाहा ओम श्रीं ह्रीं क्लीं महादुर्गाये स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्जरणेन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्च हिरण्येन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्च हिरण्येन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्च हिरण्येन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्च हिरण्येन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्च हिरण्येन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्च हिरण्येन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा ओम आ कृष्णेर सवर्तमन्वेषणमतमञ्चञ्च हिरण्येन सवितारे देहना देवाय गुणानि पश्यन् स्वाहा सूर्यार्ष्टे सम्प्राप्ते सूर्यो होमञ्चकारे सूर्यावनं प्रवक्ष्यामात्मविडं सते स्वाहा सूर्याय इदं नमः सूर्याय इदं नमः ओम कामं सूर्यार्ष्टे सम्प्राप्ते सूर्यो होमञ्चकारे सूर्यावनं प्रवक्ष्यामात्मविडं सते स्वाहा सूर्यार्ष्टे सम्प्राप्ते सूर्यो होमञ्चकारे सूर्यावनं प्रवक्ष्यामात्मविडं सते स्वाहा ओम सूर्यार्ष्टे सम्प्राप्ते सूर्यो होमञ्चकारे सूर्यावनं प्रवक्ष्यामात्मविडं सते स्वाहा ओम सूर्यार्ष्टे सम्प्राप्ते सूर्यो होमञ्चकारे सूर्यावनं प्रवक्ष्यामात्मविडं सते स्वाहा ओम सूर्यार्ष्टे सम्प्राप्ते सूर्यो होमञ्चकारे सूर्यावनं प्रवक्ष्यामात्मविडं सते स्वाहा ओम अधिदेवता प्रचय सूर्यग्रह देवतानुग्रह प्रसाद फलसिद्धिरस्तु ओम अग्निं दूतं ऋणिं अवतारं सस्य ऐक्यसुगतं स्वाहा ओम कद्रुद्राय विजयस्य प्रेष्ठवाय सस्य वचेम सत्तमकृते स्वाहा तद्देवता प्रचय देवता सूर्यग्रह देवता सुप्रीत सुप्रजन्म वरदो भवतु अक्षतुल्ल श्रोण కింద పెట్టండి ఇదే కింద పెట్టండి అక్షతలు చేతిలో తీసుకోండి ఒక చుక్క నీళ్ళు వేసుకోండి కూర్చోట్లో అక్షతలు కూర్చోట్లో सूर्यग्रह देवता सुप्रीत सुप्रसन्नो वरदो भवतु नमस्कार सूर्यग्रह देवतानुग्रह प्रसाद फलसिद्धिरस्तु तथास्तु आयुर्वर्धामेषो वर्धतां दीर्घमायुः ओम चंद्राय नमः यदा चंद्रग्रहाय स्वाहा ओम आप्यायस्व समेतुते आप्यायस्व समेतुते विश्वदस्व मनुष्य भव संगदय स्वाहा ओम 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 चंद्रार्ष्टे संप्राप्ते चंद्रो होमञ्चकारेत् चंद्रहवनं प्रवक्ष्यामि मनःपीडं सते स्वाहा ओम चंद्रार्ष्टे संप्राप्ते चंद्रो होमञ्चकारेत् चंद्रहवनं प्रवक्ष्यामि मनःपीडं सते स्वाहा ओम चंद्रार्ष्टे संप्राप्ते चंद्रो होमञ्चकारे चंद्रहवनं प्रवक्ष्यामि मनःपीडं सते स्वाहा ओम चंद्रार्ष्टे संप्राप्ते चंद्रो होमञ्चकारे चंद्रहवनं प्रवक्ष्यामि मनःपीडं सते स्वाहा ओम चंद्रार्ष्टे संप्राप्ते चंद्रो होमञ्चकारे चंद्रहवनं प्रवक्ष्यामि मनःपीडं सते स्वाहा ओम चंद्रग्रहाय इदं नमः अधिदेवता चंद्रग्रह देवता सुप्रीतः सुप्रसन्नो वरदो भवतु
అనేన అంగారగ్రవిదంగారహవనం కరిష్యే ఓం అగ్రే మూర్ధాదేవకగతపృథివ్యాయమపాకం రేతాకం సుజనుతి స్వాహ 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 ఓం కుజారిష్టే సంప్రకుజ హోమచకారేతు కుజ హవనం ప్రవక్ష్యామి రోగపీడోపశాంతే స్వాహ కుజారిష్టే సంప్రాప్తే కుజ హోమచకారి కుజ హవనం ప్రవక్ష్యామి రోగపీడోపశాంతే స్వాహ కుజారిష్టే సంప్రాప్తే కుజ హోమచకారి కుజ హవనం ప్రవక్ష్యామి రోగపీడోపశాంతే స్వాహ కుజారిష్టే సంప్రాప్తే కుజ హోమచకారి కుజ హవనం ప్రవక్ష్యామి రోగపీడోపశాంతే స్వాహ ఓం श्वना पृथ्वी भवानुषर अनिवेशने चार शर्म सप्रद स्वाहा क्षेत्रस्य प्रदना वेगम इतेरे विजयाभिषेकं विश्वमोषित्वासनं मृडाते दुषे स्वाहा कुज अंगारक ग्रहाय इदं नमः కరకన పెట్టండి చేతులు అక్షతలు తీసుకోండి అంగారక గ్రహ దేవత సుప్రీత సుప్రసన్నో మదో భవతు నలగదు నమస్కారం చేసి గట్టిగా अंगार ग्रह देवता अनुग्रह प्रसाद फलचेदायुर्वर्तम यजमान सायुर्वर्तम यशोवर्तम दीर्घमायुः अनेन बुधग्रहते बुधग्रहवनं करिष्ये ओम उद्बुद्ध्य स्वाग्रे विद्याख्य विष्टाभूते सकं सृजेधा मंचपन क्रण्वगस्तावितं विवान् मन्वादां चित्वद्वेदक स्वाहा ओम उद्बुद्ध्य स्वाग्रे विद्याख्य विष्टाभूते सकं सृजेधा मंचपन क्रण्वगस्तावितं विवान् मन्वादां चित्वद्वेदक स्वाहा ओम उद्बुद्ध्य स्वाग्ने विद्याख्य विष्टाभूते सकं सृजेधा मंचपन क्रण्वगस्तावितं विवान् मन्वादां चित्वद्वेदक स्वाहा ओम उद्बुद्ध्य स्वाग्रे विद्याख्य विष्टाभूते सकं सृजेधा मंचपन क्रण्वगस्तावितं विवान् मन्वादां चित्वद्वेदक स्वाहा ओम उद्बुद्ध्य स्वाग्ने विद्याख्य विष्टाभूते सकं सृजेधा मंचपन क्रण्वगस्तावितं विवान् मन्वादां चित्वद्वेदक स्वाहा ओम बुधारिष्टे संप्राप्ते बुधो होमचकारि बुध हवनं प्रवक्ष्य बुद्धिपीडोपशान्ते स्वाहा ओम बुधारिष्टे संप्राप्ते बुधो होमचकारि बुध हवनं प्रवक्ष्य बुद्धिपीडोपशान्ते स्वाहा ओम बुधारिष्टे संप्राप्ते बुधो होमचकारि बुध हवनं प्रवक्ष्य बुद्धिपीडोपशान्ते स्वाहा ओम बुधारिष्टे संप्राप्ते बुधो होमचकारि बुध हवनं प्रवक्ष्य बुद्धिपीडोपशान्ते स्वाहा ओम बुधारिष्टे संप्राप्ते बुधो होमचकारि बुध हवनं प्रवक्ष्य बुद्धिपीडोपशान्ते स्वाहा ओम बुधारिष्टे संप्राप्ते बुधो होमचकारि बुध हवनं प्रवक्ष्य बुद्धिपीडोपशान्ते स्वाहा ओम इदं विष्णुचक्रं निददयपदं समुडमस्य वागं श्रेय स्वाहा ओम शास्त्रशीर्षा पुरुषास्त्राक्षरास्त्रं सभूमिं विश्वदर्शवाद्यदशाङ्गलग् स्वाहा अंगारक ग्रह बुधग्रहाय इदं नमः बुधग्रह देवता सुप्रीतः सुप्रसन्नो वरदो भवतु बुधग्रह देवता अनुग्रह प्रसाद यजमान सायुर्वर्तम यशोवर्तम दीर्घमायुः अनेन गुरुग्रह गुरुग्रह हवनं करिष्ये ओम बृहस्पते दर्योरः आज्युमद्युवादिर्देशवसुत्तप्रजातस्म दृढन्ते चित्रज्ञ स्वाहा स्वाहा यदि देशवसुत्तप्रजातस्म दृढन्ते चित्रज्ञ स्वाहा అంటే అగ్నిదేవుడు ఇలా నోరు తెరుస్తాడు అప్పుడే వేయాలి అందుకు అప్పుడే ఓం बृहस्पते दर्योरः आज्युमद्युवादिकृतमज्जनेषु देदैचवसत्तप्रजास्म दृढन्ते चित्रज्ञ स्वाहा ओम बृहस्पते दर्योरः आज्युमद्युवादिकृतमज्जनेषु देदैचवसत्तप्रजास्म दृढन्ते चित्रज्ञ स्वाहा ओम बृहस्पते अतिदर्योरः आज्युमद्युवादिकृतमज्जनेषु देदैचवसत्तप्रजास्म दृढन्ते चित्रज्ञ स्वाहा ओम बृहस्पते अतिदर्योरः आज्युमद्युवादिकृतमज्जनेषु देदैचवसत्तप्रजास्म दृढन्ते चित्रज्ञ स्वाहा ओम बृहस्पते दर्योरः आज्युमद्युवादिकृतमज्जनेषु देदैचवसत्तप्रजास्म दृढन्ते चित्रज्ञ स्वाहा ओम गुरुवारिष्टे संप्र गुरु होमचकार गुरु हवनं प्रवक्ष्यामि उत्तरपीडोपशान्ते स्वाहा गुरुवारिष्टे संप्राते गुरु होमचकारे गुरु हवनं प्रवक्ष्यामि उत्तरपीडोपशान्ते स्वाहा गुरुवारिष्टे संप्राते गुरु होमचकारे गुरु हवनं प्रवक्ष्यामि उत्तरपीडोपशान्ते स्वाहा गुरुवारिष्टे संप्राते गुरु होमचकारे गुरु हवनं प्रवक्ष्यामि उत्तरपीडोपशान्ते स्वाहा गुरुवारिष्टे संप्राते गुरु होमचकारे गुरु हवनं प्रवक्ष्यामि उत्तरपीडोपशान्ते स्वाहा गुरुवारिष्टे संप्राते गुरु होमचकारे गुरु हवनं प्रवक्ष्यामि उत्तरपीडोपशान्ते स्वाहा ओम ब्रह्मज्ञानं प्रथमं पुरस्ताद्यु श्रीमतः सूर्यवेनावः स बुद्ध्यात्मास्य विष्टा सतस्य नमः स्वाहा इंद्रं वा विश्वदस्परि हवामहे जिनेभ्यः अस्माकमस्तु केवलज्ञ स्वाहा చెప్పండి
బృహస్పతయే బృహస్పతయే ఇదం నమః ఇదం నమః అని వేసాడు. నెయ్యను పొంగేసాడు. అక్షతలు వేసుకోండి, చెప్పండి. బృహస్పతి గ్రహ దేవత సుప్రీత సుప్రసన్నో వరదో భవతు. అలాగదుగా నమస్కారం చేశారు. ఇదం నమః అన్నప్పుడేమో నెయ్యను పొంగలు వేయండి. వరదో భవతు అని చెప్పినప్పుడు అక్షతలు అనేన శుక్రగ్రహ ప్రతి శుక్రగ్రహణం కరిష్యేవం శుక్రంత్యన్యదుషు వ్యాహని యజ్ఞవరివాసి విశ్వాహిమావిసు స్వదావ భద్రాది పుష్ణీరాద్రస్తు స్వాహ. ఓం శుక్రంత్యన్యదుషు వ్యాహని యజ్ఞవరివాసి విశ్వాహిమాయాసు స్వదావ భద్రాది పుష్ణీరాద్రస్తు స్వాహ. ఓం శుక్రంత్యన్యదుషు వ్యాహని యజ్ఞవరివాసి విశ్వాహిమాయాసు స్వదావ భద్రాది పుష్ణీరాద్రస్తు స్వాహ. ఓం శుక్రంత్యన్యదుషు వ్యాహని యజ్ఞవరివాసి విశ్వాహిమాయాసు స్వదావ భద్రాది పుష్ణీరాద్రస్తు స్వాహ. ఓం శుక్రంత్యన్యదుషు వ్యాహని యజ్ఞవరివాసి విశ్వాహిమాయాసు స్వదావ భద్రాది పుష్ణీరాద్రస్తు స్వాహ. శుక్రారిష్టే సంప్రాప్తే శుక్రహోమంచకారే శుక్రహవనం ప్రవక్ష్యామి పత్ని వీడోపశాంతే స్వాహ. శుక్రారిష్టే సంప్రాప్తి శుక్రహోమంచకార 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 శుక్రహవనం ప్రవక్ష్యామి పత్ని వీడోపశాంతే స్వాహ. ఓం శుక్రారిత్య సంప్రాప్త శుక్రహోమంచకార శుక్రహవనం ప్రవక్ష్యామి పత్ని వీడోపశాంతే స్వాహ. ఇంద్రాణి మాసునారిషు పత్నీమహమశ్రవం నఖ్యస్యాపరంచన జల సామృతేపతి స్వాహ. ఇంద్రమరుత్వయ బాహి సోమం యదాచార్యతే తమ ప్రణీతి తమ సూరస్యర్మన్నాభివాసంత కవిస్వయజ్ఞ స్వాహ. ఓం ఇంద్ర ఓం శుక్రగ్రహాయ ఇదము నమః. చెప్పండి. శుక్రగ్రహాయ శుక్ర అని పెట్టి అది చేయాలి. శుక్రగ్రహాయ ఇదం నమః అని మనసు పెట్టుకోండి. శుక్రగ్రహ దేవత సుప్రీత సుప్రసన్నో వరదో భవతు. నమస్కారం. శుక్రగ్రహ దేవత అనుగ్రహ ప్రసాసిద్యస్తో యజమాన సౌర్యవర్తేషు వర్తదాన్ దీర్ఘమాయుః. అనేన శనిశ్చగ్రహ ప్రీతే శనిశ్చగ్రహ మూలమంత్రవనం గరిష్యే. ఓం శమగ్నిరగ్నిస్కరచ్చన్నస్తవ సూర్యః శంవాతో వాతుర్పాపస్సద స్వాహ. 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 ఓం శనమగ్నిరగ్నిస్కరచ్చన్నస్తవ సూర్యః శంవాతో వాతుర్పాపస్సద స్వాహ. ఓం శన్యారిష్టే సంప్రాప్తే శని హోమంచకారేత్ శని హవనం ప్రవక్ష్యామి ఆయుష్పీడోపశాంతే స్వాహ. ఓం శన్యారిష్టే సంప్రాప్తే శని హోమంచకారే శని హవనం ప్రవక్ష్యామి ఆయుష్పీడోపశాంతే స్వాహ. ఓం శన్యారిష్టే సంప్రాప్తే శని హోమంచకారే శని హవనం ప్రవక్ష్యామి ఆయుష్పీడోపశాంతే స్వాహ. ఓం శన్యారిష్టే సంప్రాప్తే శని హోమంచకారే శని హవనం ప్రవక్ష్యామి ఆయుష్పీడోపశాంతే స్వాహ. ఓం శన్యారిష్టే సంప్రాప్తే శని హోమంచకారే శని హవనం ప్రవక్ష్యామి ఆయుష్పీడోపశాంతే స్వాహ. ఓం యమాయ సోమకం సునదయమాయుతాది యమకం యజ్ఞో గచ్చత్యగ్రద్వారంకృతాయ స్వాహ. ఓం ప్రజాపతేన తు దేతానం జో విశ్వా జాతాని భరితా బభూవ యత్కామాస్తి జోమస్తనో స్తువైకృత్యమతేన స్వాహ. చెప్పండి. ఓం శనేశ్వర గ్రహాయ ఇదం నమః. వేసేసారు కదా. ఇప్పుడు ఆకుతూ చేతిలో నీళ్లు వేసుకోండి. నేను చెప్పింది ఆచరణ పాత్ర. ఆచరణ పాత్ర అదే అదే కదా చెంబు. అది రాగి ఇతర చెంబు ఉంది కదా సార్. దాంట్లో నీళ్లు ఉన్నాయి కదా. చేతులకు వేసుకోండి. రెండు చేతులు దుడుచుకోండి, కళ్ళు దుడుచుకోండి. శనికి చేశాం కదా. శని నిర్వృతి పితృ కార్యాలప్పుడు పితృ శబ్దం వచ్చినప్పుడు హోమం చేసేటప్పుడు కళ్ళు దుడుచుకోవాలి, చేతులు దుడుచుకోవాలి. అక్షత చేతిలో తీసుకోండి. శనేశ్వర గ్రహ దేవత సుప్రీత సుప్రసన్నో వరదో భవతు. యజమానస్యానుగ్రహ దేవతానుగ్రహ ప్రసాదమసిద్ధిర సాయుర్వేదేశో దీర్ఘమాయుః. అనేన రౌగ్రహ ప్రతి రౌగ్రహవనం గరిష్యే. ఓం కాయాని చిత్రాబుధుతి సదారదశక కయాశిష్టార్థ స్వాహ. ఓం కాయాని చిత్రాబుధుతి సదారదశక కయాశిష్టార్థ స్వాహ. ఓం కాయాని చిత్రాబుధు సదారదశక కయాశిష్టార్థ స్వాహ. ఓం కాయాని చిత్రాబుధుతి సదారదశక కయాశిష్టార్థ స్వాహ. ఓం కాయాని చిత్రాబుధుతి సదారదశక కయాశిష్టార్థ స్వాహ. రాక్వా
राक्वारिष्टे सम्प्राप्ते राहु होमचकार राहु होमं प्रवक्ष्यामि चक्षुपीडं शान्ते स्वाहा ओम राक्वारिष्टे सम्प्राप्ते राहु होमचकार राहु होमं प्रवक्ष्यामि चक्षुपीडं शान्ते स्वाहा ओम राक्वारिष्टे सम्प्राप्ते राहु होमचकार राहु होमं प्रवक्ष्यामि चक्षुपीडं शान्ते स्वाहा ओम राक्वारिष्टे सम्प्राप्ते राहु होमचकार राहु होमं प्रवक्ष्यामि चक्षुपीडं शान्ते स्वाहा ओम राक्वारिष्टे सम्प्राप्ते राहु होमचकार राहु होमं प्रवक्ष्यामि चक्षुपीडं शान्ते स्वाहा ओम राक्वारिष्टे सम्प्राप्ते राहु होमचकार राहु होमं प्रवक्ष्यामि चक्षुपीडं शान्ते स्वाहा ओम आयंगोपचनक्रमितसरन् मातरं पुनः वितरं च प्रेम स्वाहा नमोऽस्तु सर्पेभ्यो एके च पृथ्वी अन्तरिक्षे दिव्येभ्यो नमोऽस्तु सर्पेभ्यः स्वाहा राहुग्रहाय इदं नमः राहुग्रह देवता सुप्रीतः सुप्रसन्नो वरदो भवतु नमस्कार अनेन केतुग्रहभिच्यतं यजमानस्य राहुग्रह देवतानुग्रहसासिद्रायुर्वेदेशो दीर्घमायुः केतुग्रह अनेन केतुग्रह देवताभृते केतुग्रहवनं करिष्ये ओम केतुग्रहणवन केतवे भेषोमर्योपे समशद्रजाता स्वाहा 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 ओम का केत्वारिष्टे सम्प्राप्ति केतु होमचकार केतु हवनं प्रवक्ष्यामि ज्ञान अज्ञान पीडों शान्ते स्वाहा ओम केत्वारिष्टे सम्प्राप्ति केतु होमचकार केतु हवनं प्रवक्ष्यामि ज्ञान अज्ञान पीडों शान्ते स्वाहा ओम केत्वारिष्टे सम्प्राप्ति केतु होमचकार हवनं प्रवक्ष्यामि ज्ञान अज्ञान पीडों शान्ते स्वाहा ओम केत्वारिष्टे सम्प्राप्ति केतु होमचकार हवनं प्रवक्ष्यामि ज्ञान अज्ञान पीडों शान्ते स्वाहा ओम केत्वारिष्टे सम्प्राप्ति केतु होमचकार हवनं प्रवक्ष्यामि ज्ञान अज्ञान पीडों शान्ते स्वाहा ओम सचित्र चित्र चित्रयंत्र मस्वं चित्र चित्र क्षत्रदमं द्वयोधाम चंद्रं प्रयं पुरवीरं चंद्र चंद्रा विगुणतैव स्वस्वाहा ब्रह्मा देवानां पदवी कवीनामेश मृगाणां सेना गतानां सूत्रवनां अगुसोमपत्रविच्चेतरेव स्वाहा केतुग्रहाय नमः केतुग्रहाय इदं नमः ఇక్కడ ओम ज्ञातवे सुनाम सोमराधे तो नेता देव सरपर सुदुर्गाड़ स्वनावे सिंधुदुर्दाति स्वाहा ओम वासो अश्वते प्रति जन अस्मास्मावेशन मेवो भवाने त्वेमहे प्रतन्न जशस्वने दित्योपदे सज्जतस्पते स्वाहा क्षेत्रस्य पतना वेगं हितेन विजयामसि गामस्तु घोषयित्वा सुनमृडाति दृशे स्वाहा स्वस्ति न इन्द्रो रद्धस्वस्ति न कोषा विश्वस्तिनस्ता शमरिष्टने सुस्ति नवरस्पददात स्वाहा स्वस्तिदा विष्णुरुद्राः विप्रधानस्य विचेन्द्रपुरयत्र स्वस्तिदा भयङ्कराय स्वागणानां त्वा गणपतिग्मवामहे कविं कविरामुपस्रवस्तं ज्येष्ठराज ब्रह्मणान् आनश्रणोन्नतिविश्य साधनक स्वाहा पंचलोकपालकदेवताभ्य इदं नमः ओम इंद्रांगो विश्वतस्परे हवामहे जनेभ्यः अस्माकमस्तके वलग् स्वाहा अग्रिं दूतं ऋणीमहोतारं विश्वास्य यज्ञस्य कृतज्ञ स्वाहा यमाय सोमगं यमाय जूताः यमगं यज्ञो गच्छति अग्निद्वारङ्कृताय स्वाहा मोषणपरापरपदेष्ण तृष्णया सह पदेष्ण तृष्णया सह स्वाहा निरुद्धतृष्णा वह पदेष्ण तृष्णया सह स्वाहा इमं मे वरुणश्रुतेः मध्यजामृडया त्वमंसराजः स्वाहा मरुद परमात्मा परमागदेव तम वाय ऋतस्पदे विष्णु त्वष्टुर्जामातरुद्भावां च प्रणीमहे स्वाहा
सोमादेनकं समारणन्तमासकं सोमवीरं कर्मण्यं ददादन्यमिदज्जकं समेयं विदुषं योददाश तस्मै स्वाहा नमीषा आनञ्जगतस्तस्तु दशपतिं ध्यजन्वमहुमहे वयं पूषानो यदा वेदसामसब्दे ऋषितापायरतब्दस्वस्ते स्वाहा दिक्पालक देवताभ्यो इदं नमः ओम त्रयंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकन्दनामित्युर्वृक्षेमामृता स्वाहा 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 ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकन्दनामित्युर्वृक्षेमामृता स्वाहा ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं ओम सुंसः हरित सुगोत्रोस्य उमा महेश्वरानामदेश्य रघुत्यासः सुमित्रा नाम्याः पुत्रकस्य वेंकटराजेश नामदेश्य रघुत्याः राधिका नाम्याः पुत्रकस्य कार्तिकेयानामदेश्य सर्वेषां कुटुम्बानां यजमानय पालय पालय रोगान् नाशिराशयानुवर्धय वर्धय सहजम्बो उर्वारुकन्दनामित्युर्वृक्षेमामृता स्वाहा मृत्युंजयाय इदं नमः अनेन सुदर्शन देवतानुग्रह सुदर्शनमूलमनेन सुदर्शनमूलमन्त्रावनं करिष्ये ओं नमो श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय भूपी जनवल्लभाय परा परमुषा परमात्मने परकर्म मन्त्रयन्त्रयन्त्रौषस्त्रास्त्राणि संवरसंवरुच्चोर्मोचे मोचे आयुर्वर्धय वर्धय शुत्रोर्नाशेन च साशुत ओं नमो भगवते महासुदर्शना दीप्ति ज्वालामृत सागरे सार्वदिक्षोभनकरा शास्त्रारे हुंपट परस्मै परब्रह्मणे परज्योतिषे स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपी जनवल्लभाय पराय परमुषा परमात्मने पराकर्म मन्त्रयन्त्रयन्त्रौषस्त्रास्त्राणि संवरसंवर रुच्योर्मोचे मोचे आयुर्वर्धय वर्धय रोगान्नाशेन नाशय रुद्रनाशनाय ओम सहज ओम नमो भगवते महासुदर्शनाय दीप्ति ज्वालामृत सर्वदिक्षोभनकराय सहस्राराय भूमपट परस्मै परब्रह्मणे परज्योतिषे स्वाहा ओम श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपी जनवल्लभाय पराय परमुषा परमात्मने परकर्म मन्त्रयन्त्रयन्त्रौषस्त्रास्त्राणि संवरसंवर रुच्योर्मोचे मोचे आयुर्वर्धय वर्धय रोगान्नाशय नाशय ओम नमो भगवते महासुदर्शनाय दीप्ति ज्वालामृत सर्वदिक्षोभनकराय सहस्राराय भूमपट परस्मै परब्रह्मणे परज्योतिषे स्वाहा बोलना हाँ ओके ओम भू स्वाहा ओम भू स्वाहा ओम भू स्वाहा नालू सर्वे ओम भू स्वाहा अम्मा అయిపోయింది కొద్దిగా ఉంది కదా ఒక 4 ఆహుతులు వేయండి భూ స్వాహా ఓం భూ స్వాహా ఓం స్వాహా ఓం భూ స్వాహా కొద్దిగా ఉంచండి కొద్దిగా మళ్ళీ లాస్ట్ ఓం స్వాహా ఓం భూ స్వాహా అదితే నమగస్తాహ కింద పెట్టండి తెర కింద పెట్టండి ఆకు తీసుకొని ఇట్లా ऐते नमगस्ताः नमते नमगस्ताः सरस्वते नमगस्ताः देवसवितप्रासावीः अनेन आद्य पूर्णावति लघु पूर्णावति होमं करिष्ये आमल्य अतेर्मन्यस्व अनुतेर्मन्यस्व सरस्वते नमन्नश्च देवसवितप्रासावीः देवसवितप्रसुव ऐतेर्मन्नतेर्म सरस्वते देवसवितप्रसुव ఈ నెయ్యి తీసుకోండి అమ్మ మీరు ఒక 5 ఆవుతులు వేయండి ओम भूर्भुवस्वतत्सवितुर्वरेण्यं भर्गो देवसिन्धियो यो न प्रचोदयात् ओम प्राणाय स्वाहा ओम भूर्भुवस्वतत्सवितुर्वरेण्यं भर्गो देवसिन्धियो यो न प्रचोदयात् ओम अपानाय स्वाहा ओम भूर्भुवस्वतत्सवितुर्वरेण्यं भर्गो देवसिन्धियो यो न प्रचोदयात् ओम उदानाय स्वाहा ओम भूर्भुवस्व स्वाहा ज्ञानाय स्वाहा ओम भूर्भुवस्वतत्सवितुर्वरेण्यं भर्गो देवसिन्धियो यो न प्रचोदयात् समानाय स्वाहा पंच प्राणाहुति पूर्णाहुति होमं संपूर्णम् ओम संचवे वैष्णवे पूर्णंच मांसामृतंच वैष्णंच मनामैक्षं जीवा दीवादुत्तम दीर्घाय कोनमित्र अभयंच सुखंच विधनं सुषाच सुधनंच में ओम शांति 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 नमस्कार చేసుకోండి ఆ నుకుట్లే ఉంటే నీ మొత్తం ఉంచేసిన ఆద్య శేషం గురుతేన స్వాహ పైకి ఇలా పొంగలి శేషం ఉంచండి మీకు ప్రసాదం తీసుకోండి కొంచెం శేషం ఉంచితే పొంగలి వాడుతుంది చేత్తో పట్టుకోండి మూగుడు కర్ర కింద పెట్టేసి ఒకసారి పోసేసి అమ్మ పట్టుకోండి మీరు కూడా చేపట్టు
आद्य शेषमिन्द्राजुः विश्वाः घृतेरस्वाहा చెప్పండి మీరు పలకండి నమస్కారం నమస్తే నమస్తే గార్హ గార్హ పత్యాయ పత్యాయ నమస్తే నమస్తే దక్షిణాగ్రయే దక్షిణాగ్రయే నమ నమ ఆహవనీయాయ ఆహవనీయాయ మహావేద్యై మహావేద్యై నమో నమః నమో నమః కాండద్వయోప కాండద్వయోప పాద్యాయ ఆజ్యాయ